श्रीगुरुभ्यो नमः। हरिः ओम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरवे सर्वलोकानां विशते भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। चित्रं पठतरो मूले वृद्धा शिष्या गुरुर्युवा। गुरोस्तु मौनव्याख्यानं शिष्यास्तु छिन्न संशयाः। 5661 5 6 6 1 23 पंचादि। ओम प्रजापतिरग्निमचिनुता चक्षुरपविर्भूत्वा तिष्ठत् तन्देवा बिभ्यतो नोपायन् ते छन्दोभिरात्मानं छादयित्वा उपायन्तच्छन्दसां छन्दस्त्वम् ब्रह्म वै छन्दागुंसि ब्रह्मण एतद्रूपम् यत्कृष्णाजिनं कार्ष्णीः उपानः उपमुञ्चते छन्दोभिरेवात्मानं छादयित्वा अग्निमुपचरत्यात्मनो हि गुंसायै देवनिधिर्वा एष निधीयते यदग्निरन्ये वावै निधिमगुप्तं विन्दन्ति न वा प्रतिप्रजानाति उखामाक्रामति आत्मानमेवाधिपां कुरुते गुप्त्या अथो खल्वाहुः नाक्रम्येति नैरृत्युखायदाक्रामेत्
निर्हृत्य आत्मानमपि दद्यात् निर्हृत्य आत्मानमपि दद्यात् निर्हृत्य आत्मानमपि दद्यात् तस्मान्नाक्रम्य पुरुषशीर्षमुपदधाति गुप्त्या अथो यथा ब्रूयात् एतन्मे गोपायेति तादृगेव तत् प्रजापतिर्वा अथर्वा अग्निरेव दध्यम् आथर्वणस्तस्येष्टकाः अस्थान्येतगं हवावतत् ऋषिरभ्यनुवाचेन्द्रः दधीचो अस्तभिरिति यदिष्टकाभिरग्निं चिनोति सात्मानमेवाग्निं चिनुते सात्मामुष्मिल्लोके भवति य एवं वेद शरीरं वा एतदग्नयेः शरीरं वा एतदग्नेः यच्चित्य आत्मा वै ईश्वानरः यच्चिते वै ईश्वानरं जुहोति शरीरमेव सर्गस्कृत्याभ्यारोहति शरीरं वा एतद्यजमानः सर्गस्कुरुते यदग्निं चिनुते यच्चिते वै ईश्वानरं जुहोति शरीरमेव सर्गस्कृत्यात्मनाभ्यारोहति तस्मात् तस्य नावद्यन्ति
जीवन्नेव देवानप्येति जीवन्नेव देवानप्येति जीवन्नेव देवानप्येति वैश्वानर्यर्चा पुरीशमुपदधाति वैश्वानर्यर्चा पुरीशमुपदधाति वैश्वानर्यर्चा पुरीशमुपदधाति यं वा अग्निर्वैश्वानरः यं वा अग्निर्वैश्वानरः यं वा अग्निर्वैश्वानरः तस्यैषा चितिर्यत्पुरीशम् तस्यैषा चितिर्यत्पुरीशम् तस्यैषा चितिर्यत्पुरीशम् अग्निमेव वैश्वानरं चिनुते अग्निमेव वैश्वानरं चिनुते अग्निमेव वैश्वानरं चिनुते एषा वै अग्नेः प्रिया तनूः एषा वा अग्नेः प्रिया तनूः एषा वा अग्नेः प्रिया तनूः यद्वैश्वानरः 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 प्रियामेवास्य तनुवमवरुन्धे प्रियामेवास्य तनुममवरुन्धे प्रियामेवास्य तनुममवरुन्धे अग्निस्तत्सर्गस्कृत्याग्नेर्दश च अग्निस्तत्सर्गस्कृत्याग्नेर्दश च अग्निस्तत्सर्गस्कृत्याग्नेर्दश च अग्नेर्वैदीक्षया देवाः अग्नेर्वैदीक्षया देवाः अग्नेर्वैदीक्षया देवाः विराजमाप्नुवन् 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 तिस्रो रात्रिर्दीक्षितस्यात् तिस्रो रात्रिर्दीक्षितस्यात् तिस्रो रात्रिर्दीक्षितस्यात् त्रिपदा विराट् विराजमाप्नोति त्रिपदा विराट् विराजमाप्नोति त्रिपदा विराट् विराजमाप्नोति षड्रात्रिर्दीक्षितस्यात् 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 षड्वा ऋतवः संवत्सरः षड्वा ऋतवः संवत्सरः षड्वा ऋतवः संवत्सरः संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति दशरात्रिर्दीक्षितस्यात् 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 दशाक्षरा विराट् विराजमाप्नोति दशाक्षरा विराट् विराजमाप्नोति दशाक्षरा विराट् विराजमाप्नोति द्वादशरात्रिर्दीक्षितस्यात् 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 द्वादशमासा संवत्सरः द्वादशमासा संवत्सरः द्वादशमासा संवत्सरः संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति त्रयोदशरात्रिर्दीक्षितस्यात् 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 त्रयोदशमासा संवत्सरः त्रयोदशमासा संवत्सरः त्रयोदशमासा संवत्सरः संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति
संवत्सरो विराट् विराजमाप्नोति पञ्चदश रात्रिर्दीक्षितस्यात् पञ्चदश रात्रिर्दीक्षितस्यात् पञ्चदश रात्रिर्दीक्षितस्यात् पञ्चदश वा अर्धमासस्य रात्रयः पञ्चदश वा अर्धमासस्य रात्रयः पञ्चदश वा अर्धमासस्य रात्रयः अर्धमासशः संवत्सर आप्यते अर्धमासशः संवत्सरः आप्यते अर्धमासशः संवत्सरः आप्यते संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति सप्तदश रात्रिर्दीक्षितस्यात् सप्तदश रात्रिर्दीक्षितस्यात् सप्तदश रात्रिर्दीक्षितस्यात् द्वादश मासाः पञ्चर्तवः संवत्सरः द्वादश मासाः पञ्चर्तवः संवत्सरः द्वादश मासाः पञ्चर्तवः संवत्सरः संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति चतुर्विंशतिकं रात्रिर्दीक्षितस्यात् चतुर्विंशतिकं रात्रिर्दीक्षितस्यात् चतुर्विंशतिकं रात्रिर्दीक्षितस्यात् चतुर्विंशतिरर्धमासाः संवत्सरः चतुर्विंशतिरर्धमासाः संवत्सरः चतुर्विंशतिरर्धमासाः संवत्सरः संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति त्रिविंशतिकं रात्रिर्दीक्षितस्यात् विंशतिकं रात्रिर्दीक्षितस्यात् विंशतिकं रात्रिर्दीक्षितस्यात् त्रिविंशदक्षरा विराट् विराजमाप्नोति त्रिविंशदक्षरा विराट् विराजमाप्नोति त्रिविंशदक्षरा विराट् विराजमाप्नोति मासं दीक्षितस्यात् मासं दीक्षितस्यात् मासं दीक्षितस्यात् यो मासः स संवत्सरः यो मासः स संवत्सरः यो मासः स संवत्सरः संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति संवत्सरो विराट् विराजमाप्नोति चतुरो मासो दीक्षितस्यात् चतुरो मासो दीक्षितस्यात् चतुरो मासो दीक्षितस्यात् चतुरो वा एतं मासो वसवः चतुरो वा एतं मासो वसवः चतुरो वा एतं मासो वसवः अबिभरुस्ते पृथिवीमाजयन् अबिभरुस्ते पृथिवीमाजयन् अबिभरुस्ते पृथिवीमाजयन् गायत्रीं छन्दोष्टौ रुद्राः गायत्रीं छन्दोष्टौ रुद्राः गायत्रीं छन्दोष्टौ रुद्राः तेऽन्तरिक्षमाजयन् ते एतरिक्षमाजयन् दृष्टुभं छन्दो द्वादशादित्याः दृष्टुभं छन्दो द्वादशादित्याः दृष्टुभं छन्दो द्वादशादित्याः ते दिवमाजयन् ते दिवमाजयन् जगतीं छन्दस्ततो वै जगतीं छन्दस्ततो वै
जगतीं छन्दस्ततो वै ते व्यावृतमगच्छन् ते व्यावृतमगच्छन् श्रैष्ठ्यं देवानां तस्मात् श्रैष्ठ्यं देवानां तस्मात् 12 मासो भृत्वाग्निं चिन्वीत द्वादशमासो कृत्वा किञ्चिद्वीता 12 मासाः संवत्सरः 12 मासाः संवत्सरः संवत्सरो अग्निश्चित्यः तस्याहोरात्राणीष्टकाः आप्तेष्टकमेनं चिनुते अथो व्यावृतमेव गच्छति श्रैष्ठ्यगं समानानाम् स्यात्त्रयोदश त्रिगं रात्रिर्दीक्षितः स्याद्वैते एष्टाविंशतिश्च सुवर्गाय वा एष लोकाय चीयते यदग्निस्तयन्नान्वारोहेत् स्वर्गाल्लोकाद्यजमानो हीयेता पृथिवीमाक्रमिषम् प्राणो मामाहासीत् अंतरिक्षमाक्रमिषम् प्रजामामाहासीत् दिवमाक्रमिषम् सुवरगन्मेत्याहैषवै अग्नेरन्वारोहः तेनैवैनमन्वारोहति सुवर्गस्य लोकस्य समष्ट्यै यत्पक्षसंहितां मिनुयात् कनीयागं संयज्ञक्रतुमुपेयात्
संयज्ञं क्रतुमुपेयात् पापीयस्य पावीयस्य आत्मनः प्रजा स्यात् आत्मनः प्रजा स्यात् वेदि संमितां मिनोति वेदि संहितां विनोति ज्यायागं समेव यज्ञक्रतुमुपैति ध्यायागुं समेव यज्ञक्रतुमुपैति नास्यात्मनः पापीयसी प्रजा भवति नास्यात्मनः पापीयसी प्रजा भवति सहस्रं चिन्वीता सहस्रं चिन्वीता प्रथमं चिन्वानः सहस्रसम्मितो वा अयं लोकः सहस्रसम्मितो वा अयं लोकः इममेव लोकमभिजयति इममेव लोकमभिजयति द्विसाहस्रं चिन्वीता द्विसाहस्रं चिन्वीता द्वितीयं चिन्वानः द्वितीयं चिन्वानः द्विसाहस्रं वा अन्तरिक्षम् द्विसाहस्रं वा अन्तरिक्षम् अन्तरिक्षमेवाभिजयति अन्तरिक्षमेवाभिजयति त्रिसाहस्रं चिन्वीता त्रिसाहस्रं चिन्वीता तृतीयं चिन्वानः तृतीयं चिन्वानः त्रिसाहस्रो वा असौ लोकः त्रिसाहस्रो वा असौ लोकः अमुमेव लोकमभिजयति अमुमेव लोकमभिजयति जानोदघ्नं चिन्वीता जानुदग्धं चिन्वीता प्रथमं चिन्वानः प्रथमं चिन्वानः गायत्र्यैवेमल्लोकमभ्यारोहति गायत्र्यैवेम लोकमभ्यारोहति नाभिदघ्नं चिन्वीता नाभिदग्धं चिन्वीता द्वितीयं चिन्वानः द्वितीयं चिन्वानः दृष्टुभैवान्तरिक्षमभ्यारोहति दृष्टुभैवान्तरिक्षमभ्यारोहति ग्रीवदघ्नं चिन्वीता ग्रीवदग्धं चिन्वीता तृतीयं चिन्वानः तृतीयं चिन्वानः जगत्यैवामुल्लोकमभ्यारोहति जगत्यैवामुल्लोकमभ्यारोहति नाग्निं चित्वा रामामुपेयात् नाग्निञ्चित्वा रामामुपेयात् अयो नौरेतो धास्यामीति अयो नौरेतो धास्यामीति
न द्वितीयं चित्वा न द्वितीयं चित्वा न द्वितीयं चित्वा अन्यस्य स्त्रियमुपेयात् अन्यस्य स्त्रियमुपेयात् अन्यस्य स्त्रियमुपेयात् न तृतीयं चित्वा अन्न तृतीयं चित्वा अन्न अन्नल्लै न न तृतीयं चित्वा न तृतीयं चित्वा काञ्चनोपेयात् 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 प्रेतो वा एतान्निधत्ते केतो वा एतन्निधत्ते केतो वा एतन्निधत्ते यदग्निञ्चिनुते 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 यदुपेयाद्रेतसाव्यर्थ्येत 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 अथो खल्वाहुः अथो खल्वाहुः अप्रजस्यन्तद्यन्नोपेयादिति अप्रजस्यं तद्यन्नोपेयादिति अप्रजस्यं तद्यन्नोपेयादिति यद्रेतस्य चावुपदधाति यद्रेतस्य चावुपदधाति यद्रेतस्य चावुपदधाति ते एव यजमानस्य रेतो बिभृतः ते एव यजमानस्य रेतो विवृतः ते एव यजमानस्य रेतो विवृतः तस्मादुपेयात् तस्मादुपेयात् रेतसो स्कन्दाय रेतसो स्कन्दाय त्रीणि वावरेतागुंसि त्रीणि वावरेतागुंसि पिता पुत्रः पौत्रः पिता पुत्रः पौत्रः यद्वे रेतस्य चौ यद्वेरेतस्य चौ उपदध्याद्रेतोऽस्य विच्छिन्द्यात् तिस्र उपदधाति रेतसः सन्तत्यै इयं वाव प्रथमा रेतसिग्वाग्वा इयम् तस्मात् पश्यन्ति मां पश्यन्ति तस्मात् पश्यन्ति मां पश्यन्ति वाचं वदन्ति मन्तरिक्षम् वाचं वदन्ति मन्तरिक्षम् द्वितीया प्राणो वा अन्तरिक्षम् द्वितीया प्राणो वा अन्तरिक्षम् तस्मान्नान्तरिक्षं पश्यन्ति न प्राणमसौ
तृतीया चक्षुर्वा असौ तृतीया चक्षुर्वा असौ तृतीया चक्षुर्वा असौ तस्मात् पश्यन्त्यमुं पश्यन्ति तस्मात् पश्यन्त्यमुं पश्यन्ति तस्मात् पश्यन्त्यमुं पश्यन्ति चक्षुर्यजुषेमां चामुं चोपदधाति चक्षुर्यजुषेमां चामुं चोपदधाति चक्षुर्यजुषेमां चामुं चोपदधाति मनसा मध्यमाम् मनसा मध्यमाम् येषां लोकानां क्लृप्त्यै येषां लोकानां क्लिप्त्यै अथो प्राणानामिष्टः अथो प्राणानामिष्टः यज्ञो भृगुभिराशीर्दाः यज्ञो भृगुभिराशीर्दाः वसुभिस्तस्य त इष्टस्य वसुभिस्तस्य त इष्टस्य वीतस्य द्रविणेह भक्षीयेत्याह वीतस्य द्रविणेह भक्षीयेत्याह स्तुतशस्त्रे एवैतेन दुहे उदशस्त्रे एवैतेन दुहे पिता मातरिष्वा छिद्रा पिता मातरिष्वा छिद्रा पदाधा अच्छिद्रा उषिजः पदाधा अच्छिद्रा उषिजः पदानुतक्षुः सोमः पदानुदक्षुः सोमः विश्वविन्नेतानेषत् विश्वविन्नेतानेषत् बृहस्पतिरुक्था मदानि शगंसि षदित्याह बृहस्पतिरुक्था मदानि शगंसि षदित्याह एतद्वा अग्नेरुक्थम् एतद्वा अग्नेरुक्थम् तेनैवैनमनुशगंसति तेनैवैनमनुशगंसति मिनुया तृतीयं चिन्वानः इनुया तृतीयं चिन्वानः स्त्रियं पौत्रश्च वै सप्त च प्रियं पौत्रश्च वै सप्त च सूयते वा एषोऽग्नीनाम् सूयते वा एषोऽग्नीनाम् यौखायां भ्रियते यदधः सादयेत् गर्भाः प्रपादुकाः स्युः अथो यथा सवात् प्रत्यवरोहति
तादृगेव तदा सन्धि साधयति तादृगेव तदा सन्धि साधयति तादृगेव तदा सन्धि साधयति गर्भाणां धृत्यै गर्भाणां हृद्यैः अप्रपादायाथोऽसवमेवैनं करोति अप्रमादायातो सममेवैनं करोति अप्रमादायातो सममेवैनं करोति गर्भो वा एष यदुःख्यः गर्भो वा एष यदुःख्यः गर्भो वा एष यदुःख्यः योनिश्चिक्यं यच्छिक्यात् योनिश्चिक्यै यच्छिक्यात् योनिश्चिक्यै यच्छिक्यात् उखान्निरुहेत् उखानिरुहेत् योनेर्गर्भन्निर्हण्यात् योनेर्गर्भन्निर्हण्यात् षडुद्यामगं शिक्यं भवति षडुद्यामगं शिख्यं भवति षडुद्यामगं शिख्यं भवति षोडाविहितो वै पुरुषः षोडाविहितो वै पुरुषः षोडाविहितो वै पुरुषः आत्मा च शिरश्च आत्मा च शिरश्च आत्मा च शिरश्च चत्वार्यङ्गान्यात्मन्नेवैनं बिभर्ति चत्वार्यङ्गान्यात्मन्येवैनं बिभर्ति चत्वार्यङ्गान्यात्मन्येवैनं बिभर्ति प्रजापतिर्वा एष यदग्निः प्रजापतिर्वा एष यदग्निः प्रजापतिर्वा एष यदग्निः तस्योखाचोलुखलं च तस्योखाचोलुकलं च तस्योखाचोलुकलं च स्तनौ तावस्य प्रजा उपजीवन्ति स्तनौ तावस्य प्रजा उपजीवन्ति स्तनौ तावस्य प्रजा उपजीवन्ति यदुखाञ्चोलुखलं चोपदधाति यदुखाञ्चोलुकलं चोपदधाति यदुखाञ्चोलुकलं चोपदधाति ताभ्यामेव यजमानो मुष्मिल्लोके एग्निन्दुहे ताभ्यामेव यजमानो मुष्मिल्लोके एग्निन्दुके ताभ्यामेव यजमानो मुष्मिल्लोके एग्निन्दुके संवत्सरो वा एष यदग्निः संवत्सरो वा एष यदग्निः संवत्सरो वा एष यदग्निः तस्य त्रेधा विहिता इष्टकाः तस्य त्रेधा विहिता इष्टकाः तस्य त्रेधा विहिता इष्टकाः प्राजापत्या वैष्णवीः राजापत्या वैष्णवीः राजापत्या वैष्णवीः वैश्वकर्मणिरहोरात्राणि वैश्वकर्मणिरहोरात्राणि एवास्य प्राजापत्याय दुःख्यं बिभर्ति एवास्य प्राजापत्याय दुःख्यं बिभर्ति एवास्य प्राजापत्याय दुःख्यं बिभर्ति प्राजापत्या एव तदुपधत्ते प्राजापत्या एव तदुपदत्ते प्राजापत्या एव तदुपदत्ते यत्समिध आदधाति यत्समिध आदधाति
वैष्णवा वै वनस्पतयः वैष्णवा वै वनस्पतयः वैष्णवा वै वनस्पतयः वैष्णवीरेव तदुपधत्ते वैष्णवीरेव तदुपदत्ते वैष्णवीरेव तदुपदत्ते यदिष्टकाभिरग्निं चिनोति यदिष्टकाभिरग्निं चिनोति यदिष्टकाभिरग्निं चिनोति यं वै विश्वकर्मा इयं वै विश्वकर्मा इयं वै विश्वकर्मा वैश्वकर्मणीरेव तदुपधत्ते विश्वकर्मणीरेव तदुपधत्ते विश्वकर्मणीरेव तदुपधत्ते तस्मादाहुस्त्रिवृदग्निरिति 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 तं वा एतं यजमान एव चिन्वीता तं वा एतं यजमान एव चिन्वीता तं वा एतं यजमान एव चिन्वीता यदस्यान्यश्चिनुयात् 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 यत्तं दक्षिणाभिर्नराधयेत् यत्तं दक्षिणाभिर्नराधयेत् यत्तं दक्षिणाभिर्नराधयेत् अग्निमस्य वृञ्जीता अग्निमस्य वञ्चिता अग्निमस्य वञ्चिता योऽस्याग्निं चिनुयात् योऽस्याग्निं चिनुयात् योऽस्याग्निं चिनुयात् तं दक्षिणाभिराधयेत् तं दक्षिणाभिराधयेत् तं दक्षिणाभिराधयेत् अग्निमेव तत्स्पृणोति अग्निमेव तत्स्पृणोति अग्निमेव तत्स्पृणोति षोडाविहितो वै वैष्णवीरन्यो विगंशतिश्च षोडाविहितो वै वैष्णवीरन्यो विगंशतिश्च षोडाविहितो वै वैष्णवीरन्यो विगंशतिश्च प्रजापतिरग्निमचिनुता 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 हरिः ॐ अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर हरिः ॐ